पद्मरागपद्धतिः सप्तदशी। प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीं पदैकनियतां तस्य पद्मवासामिवापरां। प्रपद्ये रङ्गनाथस्य पादुकां पद्मरागिणीं पदैकनियतां तस्य पद्मवासामिवापराम्। अतिवाङ्मनसं विचिन्त्य शौरेः पदरक्षे पदपद्मसौकुमार्यं परिपुष्यसि पद्मरागभासा पदवीमाहितपल्लवामिव त्वम्। पदपल्लवसङ्गिभिः प्रदीप्तैः अधिकोल्लासिभिरम्ब पद्मरागैः अनलेशयनं क्वचिन्मुरारेः अविसंवादयसीव पादुके त्वम्। विवृणोति रङ्गपतिरत्नपादुके त्वयि पद्मरागमणिपद्धतिः शुभा निबिडोरुसङ्घटनपीडनक्षरन् मधुकैटभक्षतजपङ्कवासनां। प्रतियन्ति रङ्गपतिपादुके जनाः तव पद्मरागमणिरश्मिसन्ततिम् अभिजग्मुषां त्वदनुभावखण्डितात् अगसञ्चयाद्विगलितामसृक्छटाम्। पश्यन्ति रङ्गेश्वरपादुके त्वां पौराङ्गनास्पर्शितरागबन्धां शृङ्गारयोनेर्ज्वलनस्य दीप्तैः अङ्गारजालैरिव पद्मरागैः अवैमि दोषामपगमस्य हेतुम् तमोपहां संवृतपद्मरागाम् अशेषवन्द्यां मणिपादुके त्वां रङ्गेश सूर्योदयपूर्वसन्ध्याम्। अवाप्य पादावनिरङ्गवर्तुः पादाम्बुजे पल्लवसंस्तराभां त्वत्पद्मरागद्युतयो भजन्ते कालानलत्वं कलुषाम्बुधेर्नः। निसर्गसिद्धं मणिपादरक्षे देवस्य रङ्गावसथप्रियस्य बालार्कवर्णाः पदपद्मरागं त्वत्पद्मरागाः पुनरुक्तयन्ति। पदेन विश्वं मणिपादरक्षे पत्न्या समं पालयतो मुरारेः यशःपयोधौ परिकल्पयन्ति प्रवाळशोभां तव पद्मरागाः। अर्चिष्मती काञ्चनपादरक्षे प्रस्तौति ते पाटलरत्नपङ्क्तिः रेखारथाङ्गस्य महः प्रपञ्चं रङ्गेशपादाम्बुजमध्यभाजः। त्वयैव पादावनिशोणरत्नैः बालातपं नूनमुदीरयन्त्या पद्मापतेः पादतलप्ररूढं रेखाम्बुजं नित्यमबूदनिद्रम्। नित्यं निजालोकपथं गतानां श्रेयो दिशन्तीं श्रुतपद्मरागां महीयसीं माधवपादरक्षे मन्यामहे मङ्गलदेवतां त्वाम्। देवस्य रङ्गरसिकस्य विहारहेतोः आत्मानमङ्घ्रिकमले विनिवेद्य पूर्वं प्रायो निवेदयसि शोणमणिप्रकाशैः प्रत्यूषपद्मकलिकां पदरक्षिणि त्वम्। प्रत्यङ्मयस्य हविषः प्रणवेन देवी प्रक्षेपणाय परमार्थविदां मुनीनां प्राज्यां मुकुन्दचरणावनिपद्मरागैः पर्यायपावकशिखां भवतीं प्रतीमः। सम्पद्यते तव पदावनिपद्मरागैः प्रस्थानमाङ्गलिकहोमहुताशनश्रीः क्षीराहुतिर्भवति यत्र विकल्पगङ्गा रङ्गेश्वरस्य रुचिरानखरश्मिधारा। आमुञ्चतामरुणयावकपङ्कलक्ष्मीं शोणाश्मनां तव पदावनिकान्तियोगात् पद्मासहायपदपद्मनखाश्रयन्ते सन्ध्यानुरञ्जितसुधाकरबिम्बशोभा। स्थाने तवाच्युतपदावनि पद्मरागाः तेजोमयाः प्रशमयन्ति तमो मदीयं। चित्रं तदेतदिह यज्जनयन्ति नित्यं रागात्मकेन महसा रजसो निवृत्तिम्। पद्माकरान्तरविकासिनि रङ्गभर्तुः पीत्वा पदावनि मधूनि पदारविन्दे शोणोपलद्युतिमयीं सुभगप्रचारां मन्ये बिवर्षि महतीं मदरागशोभाम्। पादावनि प्रसृमरस्य कलेर्युगस्य प्रायेण सम्प्रति निवारयितुं प्रवेशं श्रीरङ्गसीम्नि तव शोणमणिप्रसूतः प्राकारमग्निमयमारभते प्रकाशः। लीलागृहान्तरविहारिणि रङ्गनाथे लाक्षारसैररुणरत्नमयूखलक्ष्यैः प्रायेण रञ्जयति पादसरोजयुग्मं सैरन्ध्रिकेव भवती मणिपादरक्षे। रङ्गेशितुर्विहरतो मणिपादरक्षे रथ्यान्तरे सुमनसः परिकीर्यमाणाः त्वत्पद्मरागकिरणच्छुरणाद्भजन्ते सन्ध्यातपान्तरिततारकपङ्क्तिलक्ष्मीं। रङ्गाधिराजपदरक्षिणि बिभ्रतस्त्वां गङ्गातरङ्गविमले गिरिशस्य मौळौ संवर्धयन्ति महसा तव पद्मरागाः शैलात्मजाचरणयावकपङ्कलक्ष्मी। शरणमुपगतानां शर्वरीं मोहरूपां शमयतु मुदयस्तान् मन्महे बालसूर्यान्। पदसरसिजयोगाद्रङ्गनाथस्य भूयः परिणमदरुणिं नः पादुके पद्मरागान्। हरिपदरुचिराणां पादुके तावकानाम् अरुणमणिगणानां नूनमर्धेन्दुमौलिः प्रणतिसमयलग्नां वासनामेव धत्ते कळमकणिशकान्तिस्पर्धिनीभिर्जटाभिः। प्रतिविहरणमेते पादुके रङ्गभर्तुः पदकमलसगन्धाः पद्मरागास्त्वदीयाः तरुणतपनमैत्रीम् उद्वहद्भिर्मयूखैः स्थलकमलविभूतिं स्थापयन्त्यव्यवस्थाम्। अयमनितरभोगान् रञ्जयन् वीतरागान् अरुणमणिगणानां तावकानां प्रकाशः मधुरिपुपदरक्षे मंशुजाज्वल्यमानः शलभयति जनानां शाश्वतं पापराशिं। प्रचुरनिगमगन्धाः पादुके रङ्गभर्तुः पदकमलसमृद्धिं प्रत्यहं भावयन्तः ददति शकलयन्तो गाढमन्तस्तमिस्रं समुचितमरुणत्वं तावकाः पद्मरागाः। लाक्षालक्ष्मीमधररुचके रङ्गिणः पादरक्षे वक्त्राम्भोजे मदपरिणतिं पद्मरागद्युतिस्ते कर्णोपान्ते किसलयरुचिं देवि सेवानतानां सीमन्ते च त्रिदशसुदृशां सौति सिन्दूरशोभा। अरुणमणयस्तवैते हरिपदरागेण लब्धमहिमानः गमयन्ति चरणरक्षे द्विमणिगणं ज्योतिरिङ्गणताम्। अरुणमणयस्तवैते हरिपदरागेण लब्धमहिमानः गमयन्ति चरणरक्षे द्विमणिगणं ज्योतिरिङ्गणताम्। इति श्रीपादुकासहस्रे पद्मरागपद्धतिः 17।